ॐ नमो वेङ्कटेशाय। वेङ्कटेशो वासुदेवः प्रद्युम्नो गवितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनम् सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिं कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अतोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्रकारः पुरातनः रामनाथो महीभर्ता भूधरः पुरुषोत्तमः हौलपुत्रप्रियं शान्तो ब्रह्मादीनं वरप्रदः श्रीनिधिं सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचनम् भूतवासो गिरिवासुः श्रीनिवासः श्रियः पतिः अच्युतानन्दगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि